अथ रुद्रकवचम्। अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दुर्वासा ऋषिः अनुष्टुप्छन्दः त्र्यम्बको रुद्रो देवता। ॐ बीजम् ह्रीं शक्तिः क्रों कीलकम् मम मनोभीष्टसिद्ध्यर्थे जपे विनियोगः हरामित्यादिषड्दीर्घैः षडङ्गन्यासः। ध्यानम् शान्तम् पद्मासनस्थम् शशिधरमकुटम् पञ्चवक्त्रम् त्रिनेत्रम् शूलम् वज्रम् च खड्गम् परशुमभयदम् दक्षभागे वहन्तम् नागम् पाशम् च घण्टाम् प्रलयहुतवहम् साङ्कुशम् वामभागे नानालङ्कारयुक्तम् स्फटिकमणिनिभम् पार्वतीशम् नमामि। दुर्वासा उवाच प्रणम्य शिरसा देवम् स्वयम्भुम् परमेश्वरम् एकम् सर्वगतम् देवम् सर्वदेवमयम् विभुम् रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये। अहोरात्रमयम् देवम् रक्षार्थम् निर्मितम् पुरा रुद्रो मे चाग्रतः पातु पातु पार्श्वौ हरस्तथा शिरो मे ईश्वरः पातु ललाटम् नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखम् पातु महेश्वरः कर्णयोः पातु मे शम्भुः नासिकायाम् सदाशिवः वागीशः पातु मे जिह्वाम् ओष्ठौ पात्वम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवाम् बाहूंश्चैव पिनाकधृत् हृदयम् मे महादेवः ईश्वरो व्यात् स्तनान्तरम् नाभिम् कटिम् सवक्षश्च पातु शर्व उमापतिः बाहुमध्यान्तरम् चैव सूक्ष्मरूपः सदाशिवः सर्वम् रक्षतु सर्वेशो गात्राणि च यथाक्रमम् वज्रशक्तिधरम् चैव पाशाङ्कुशधरम् तथा गण्डशूलधरम् नित्यम् रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्ध्यायाम् राजभवने विरूपाक्षस्तु पातु माम् शीतोष्णा तथा कालेषु तुहिनद्रुमकण्टके निर्मनुष्ये समे मार्गे त्राहि माम् वृषभध्वजः इत्येतद्रुद्रकवचम् पवित्रम् पापनाशनम् महादेवप्रसादेन दुर्वासो मुनिकल्पितम् ममाख्यातम् समानेन भयम् विन्दति क्वचित् प्राप्नोति परमारोग्यम् पुण्यमायुष्यवर्धनम् विद्यार्थी लभते विद्याम् धनार्थी लभते धनम् कन्यार्थी लभते कन्याम् न भयम् विन्दते क्वचित् अपुत्रो लभते पुत्रम् मोक्षार्थी मोक्षमाप्नुयात् त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि माम् पार्वतीनाथ त्राहि माम् त्रिपुरान्तक पाशम् खट्वाङ्गदिव्यास्त्रम् त्रिशूलम् रुद्रमेव च नमस्करोमि देवेश त्राहि माम् जगदीश्वर शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमनागमने चैव त्राहि माम् भक्तवत्सल त्वम् चित्तम् त्वम् मानसम् च त्वम् बुद्धिस्त्वम् परायणम् कर्मणा मनसा चैव त्वम् बुद्धिश्च यथा सदा ज्वरभयम् छिन्दि सर्वज्वरभयम् छिन्दि ग्रहभयम् छिन्दि सर्वशत्रून्निवर्त्यापि सर्वव्याधिनिवारणम् अस्य रुद्रलोकम् सङ्गच्छति श्रीरुद्रलोकम् सङ्गच्छत्योम् नमः इति श्रीस्कान्दपुराणे दुर्वासप्रोक्तम् श्रीरुद्रकवचम्।